गर्भशम्भूतं कर्पूरं सुप्रदीपिकाम् आरारदिक्यमहं गुरुमे वस्य मे वरदा भवा कर्पूरनीराञ्जनं समर्पयामि मातेश्वरि गङ्गादेव्यै नमः जलेन शीतलीकरणां पात्रमध्ये स्थितं तोयं भ्रामितं देविकोपरि मङ्गलगणं मनुष्याणां सर्वं पापं व्यपोहति सर्वं कष्टं व्यपोहति सर्वं दुःखं व्यपोहति आरारतिग्रहणं हस्तौ प्रक्षालनम् मन्त्रपुष्पाञ्जलिः ॐ जत्रेण यज्ञमयजं देवास्तानि धर्माणि प्रथमान्यासन्ना देहनागं महिमानः सदं यत्र पूर्वे साध्याः सन्धिदेवाः गङ्गातरङ्गरमणीय जटाकलाप गौरी निरन्तरविभूषितवामभाग गमदापहार वाराणसी पुरपतिं भज विश्वनाथ गंगा गंगेति अप्रयात योजनानां सदैरपि उच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति नानः सुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाणः परमेश्वरी मन्त्रपुष्पाञ्जलिं समर्पयामि मङ्गेश्वरि गङ्गादेव्यै नमः ॐ तीर्थानि प्रचरं श्रीकास्तानि भङ्गिनः दुर्भाग्योजत्रयोजने वधन्वा निजन्मसे नमः सर्वितार्थाय जगदाधार